अवंतिका वैशाली द्वारिका धेया पुरी तक्षशिला गया वैशाली द्वारिका धेया पुरी तक्षशिला गया रागः पाटलिपुत्रं विजयानगरं महत् प्रयाग पाटलिपुत्रं विजयानगरं महत् इंद्रप्रस्थं सोमनाथ तथा अमृतसप्रियम् इंद्रप्रस्थं सोमनाथ तथा अमृतसराप्रियम् चतुर्वेदः पुराणानि सर्वोपनिषदस्तथा चतुर्वेदा पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं च गीता दर्शनानि च रामायणं भारतं च गीता सद्दर्शनानि च जैनागमस्त्रिपिटिका गुरुग्रन्थः सताम् जैनागमस्त्रपिटिका गुरुग्रन्था सताङ्गिरा एष ज्ञाननिधिः श्रेष्ठः श्रद्धो हृदय